दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसर्वसुखमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति। श्रीदारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलं वारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति। दाम्पत्यदीर्घसर्वसुखमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति।
ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयविवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयविवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयविवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलं वारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति श्रीमारुतेः स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुख सर्वमनोरथाप्ति
श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। मारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलं वरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुते स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवरणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति।
श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे साधन कल्याणमङ्गलवर्णं च दाम्पत्यदीर्घसर्वमनोरथाप्ति। श्रीमारुतेः स्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवर्णं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति। श्रीमारुतेस्तवमहो नितरां तनोति। ॐ दारिद्र्यदुःखदहनं विजयं विवादे
कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति ॐ दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति श्रीमारुते स्तवमहो नितरां तनोति ॐ दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलं दाम्पत्यदीर्घसुखसर्वमनोरथाप्ति